अनन्तं वासुकिं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रं तक्षकं कालियं तथा एतानि नवनामानि नागानां च महात्मानां सायंकाले पठेन्नित्यं प्रातःकाले विशेषतः संतानं प्राप्यते नूनं संतानस्य च रक्षकाः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत् सर्वदर्शनकाले वा पूजाकाले च यः पठेत् तस्य विषभयं नास्ति सर्वत्र विजयी भवेत्। ओम नागराजाय नमः प्रार्थयामि नमस्करोमि इति श्री नवनाग